जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ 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 जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ
जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम् ॐ जटाजूटसमायुक्तम् अर्धेन्दुकृतलक्षणं लोचनत्रयसंयुक्तं पद्मेन्दुसदृशाननम्। भक्ति और ज्ञान से जुड़ने के लिए भक्ति ज्ञान संचार चैनल को अभी सब्सक्राइब करें। जय श्री राम।